देवी महात्म्यम दुर्गा सप्तती प्रथमोध्याय मधुकटभवधो नाम प्रथमोध्याय अस्प्रथमचरित ब्रह्म ऋषि शक्ति गायत्रीछंद नंदशक्ति रक्तद्ति का ऋग्वेद अग्निस्तस्व श्री महाकाली प्रीत्यर्दे प्रथम चरित्र जपे विनियोग ध्यान खड्गम चक्र गदे शुचाप परिघान शूलम भुषुंडी शि शंखम संदी करयना सर्वांग भूषावृता नीलाश्मीर्ति मास्य पादशका सेवे महाकालिका यामस्तौ स्वीते हरौ कमलजो हंतु मधुम कैटभम ಓಂ ನಮಶ್ಚಂಡಿ ಓಂ ಐಂ ಮಾರ್ಕಂಡೇಯ ಉಚ ಸಾವರ್ಣಿ ಸೂರ್ಯತನಯೋ ಯೋಮನು ಕಥ್ಯತೆಷ್ಟ ನಿಶಾಮಯ ತದುತ್ಪತ್ತಿರಗದ ಮಮ್ಮ ಮಹಾ ಯಥಮನ್ವಂತರಾಧಿ ಸ ಬೂವ ಮಹಾಭಾ ಸಾವರ್ಸ್ತನೋ ರವೆ ಪೂರ್ವಂ ಚೈತ್ರವಂಶ ಚೈತ್ರವಂಶಸ ಸುರಥೋ ನೂಟ್ ಸಮೇ ಕ್ಷಿತಿಮಂಡ್ ಪಾಲಯತ ಸಜಾ ಪುತ್ರಸ ಬೂವು ಶತ್ರುವೋ ಭೂಪ ಕೋಲಂಸಿ ಸೈರಭವದ್ಯು ಮತಿಪ್ರಬಲದಂಡಿ ನೂನೈರ ಪಿ ಸ ತೈರ್ಯುದೆ ಕೋಲಾಧ್ವಂಸಿರ್ಜಿ ತತ ಸ್ವುರ ಮಾಯ ಅಜದೇಶ आक्रांत महाभागस्तयस्तदा प्रबलारिभी है। अमात्य इर्बली विर्दुष्टाय दुर्बलस्य दुरात्मभी कोशो बलम चाप्रुतम तत्रापि स्वपुरे ततः। ततो मृगयाव्याजेन खूरतस्वाम्य स भूपति एकाकी हयमारुह्य जगामा गहनम वनम्। सत्तत्राश्रममद्राक्षी द्विजवर्यस्य मेदसा। प्रशातश्वापदाकर्ण मुनिशिष्योपोभित तस्थ कंचितित्स कालम च मुनिना तेन सत्कृत इतश्चेत विचर तस्वराश्रम सौ चिंता त्र मम्वाकेतन मत्पूर्व पाली पूर्व मै हीन पुरि मद्वृत्सद्वृत्त रधर्मता पाल तेना न जाने स प्रधानो मे शूरहस्ति सदा मदः मम वैरिवशं यातः कान्भोगानुपलप्स्यते ये ममानुगता नित्यं प्रसादधनभोजनैः अनुवृत्तिं ध्रुवं तेद्य कुर्वन्त्यन्यमहीभृताम् असम्यग्व्ययशीलैस्तैः कुर्वद्भिः सततं व्ययं सञ्चितः सुतिदुःखेन क्षयं कोशो गमिष्यति एतच्चान्यच्च सततम् चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्याशे वैश्यमेकम् ददर्श सः स पृष्टस्तेन कस्त्वम् भो हेतुश्च कः सशोक इव कस्मात्वं दुर्मना इव लक्ष्यसे इत्याकर्ण्य वचस्तस्य भूपतेः प्रणयोदितम् प्रत्युवाच स तम् वैश्यप्रश्रयावनतो नृपम् वैश्य कुले सर्नाम वैश्योहमुत्पन्नो धनीकारेरस्त धनलोभाद साधु पुत्रैरादाय मे मेधनम वनम्यागत दुखी निरस्तबंधु सो ने पुत्रण कुशलाकुशलामिकं प्रवृत्ति स्वजना चाराण चात्र संस्थित किं नु तुहे किन्नु किंतम कथम ते किन्नु सदृत्ता दुर्वृत्ता किन्नु मे सुताजोवाच येस्थ भवांुग पुत्रदारादिर्दन तेषुमत स्नेहमनुबध्नाति मानसम् वैश्य उच तथा भगत वच करोमि न बघ्ना मम निष्ठुता मन अय संज्य पितृस्नेहम धनलुग्धर्रा पति स्वजन हादम च हादेष्व मे मन किन्नाजा जाननिपी महामते येम प्रवण चित्त विगुणेष्वि बंधुषु तेषां कृते मे निःश्वासो दौर्मनस्यं च जायते करोमि किं यन्नमनस्तेष्वप्रीतिषु निष्ठुरम् मार्कण्डेय उवाच ततस्तौ सहितौ विप्रतम् मुनिम् समुपस्थितौ समाधिर्नामवैश्योऽसौ स च पार्थिवसत्तमः कृत्वा तु तौ यथान्यायम् न्यायम् तेन संविदम् उप्पविष्टौ कथा काश्चित चक्रतुर वैश्य पार्थिवौ राजोवाचा भगवमस्त्वामहम प्रष्टुमिच्छाम्येकं वदस्वत दुःखाय यन्मे मनसः स्वचित्ताय ततां विना ममत्वं गत राज्यस्य राज्याङ्गेश्व किलेश्वपि जानतोपि यथाज्ञस्य किमे अयम च निकृत पुत्रैर्दारैर्भृत्यैस्तथोज्जित स्वजनेन च संत्यक्त स्तेषु हार्दी तथाप्यति एवमेष तथाहं च द्वावप्यंत दुःखितौ दृष्टदोषेऽपि विषये मम त्वाकृष्टमानसौ तत्कि मेतन्महाभाग यन्मोहो ज्ञानिनोरपि ममास्य च भवत्येषा विवेकान्धस्य मूढता ऋषिवाच ज्ञानमस्ति समस्या जनो गोचरे विषयाच याति चंप पृथक पृथक दिवांधारा प्राणि केचिदरात्र वंधापरे केचिदिवा तथा रात्रन स्तु्यदृष्ट ज्ञानो मनुजा सत्यं किंतु ते नि कव यहाँ सर्व पशुपक्षिमृगादय ज्ञान पशु चन्मनुष्याण युगपक्षिण मनुष्याण चा्यम तथोभ सति पश्यता पतगा चावचंचुषु कण मोक्षादृतान् मोहात्पीड्यमी क्षुधा मानुषा मनुजव्याघ्र सालाषा सुता लोभात्पकारावेता किं न पश्यसि तथा मम ते मोहगर्ते निपति प्रभावेन संसारस्थिकारिणा तन्नात्र विस्मय कार्यो योग निद्रा जगत्पते तया तमूह्यते जगत् चेतांसि देवी भगवती ही सा बलादाकृष्य मोहाय प्रयच्छति तया विसृज्य विश्व जगदेतराचरम सैषा प्रसन्ना वरदान नृण मुक्त साद्या पर मुक्तिर्हेतुभूता सनातनी संसारबंधे सव सर्वेरेजोवाच भगवान का ही सा देवी महामायेति यां भवान् द्रबीति कथं उत्पन्ना सा कर्मास्याश्च किम् द्विजः यत् प्रभावा च सा देवी यत् स्वरूपायदुभवत् तत् सर्वं श्रोतुम् इच्छामि त्वत्तो ब्रह्मविदाम् वरा ऋषिरुवाच नित्यैव सा जगन्मूर्तिस्तया सर्वमिदं ततम् तथापि तत्समउत्पत्तिर्बहुधा तत श्रूयतां मम देवा नाम कार्यसिध्यर्थम माविर्भवति सायदा उत्पन्नेति तदा लोके सा नित्याप्य विधियते योगनिद्रां यदा विष्णुर्जगत्ये कारणविकृते अस्थिर्य शेषमभजत् कल्पान्ते भगवान प्रभु तदा द्वअवसुरौ घोरौ विख्यातौ मधुकैतभौ विष्णुकर्णमलोदौ तौ हन्तुम ब्रह्माणामुद्यतौ स कमले विष्णु स्थितो ब्रह्मा प्रजापति दृष्ट्वा तसुर चौग्रौ प्रसुक्त तामे तुष्टावयोग निद्राग्रहृदय स्थित विबोधनार्थय हरेर् हरिनेता विश्वरीगद्धात्रीं स्थिति संहारकारिणी निद्रां भगवतीं विष्णरतुलां तेजसः प्रभुः ब्रह्मोवाच त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारः स्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्याविशेषतः त्वमेव सन्ध्या सावित्री त्वं देवि जननी परा त्वयैतद्धार्यते विश्वं सृज्यते जगत् त्वयाईतत् पाल्यते देवी त्वमत्स्यन्ते च सर्वदा विश्रुष्टौ सृष्टि रूपात्वं स्थिति रूपा, रूपा च पालने तथा समृत्ति रूपान्ते जगतोस्य जगन्मये महाविद्या महामाया महामेधा महास्मृति महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रय विभाविनी कामारात्रिर्मोहरात्रि दारुणा वस्वीरीबोधलक्षण लज्जा शांति शांति शातिषातिर खड्गिनी शूलिनी घोरा गदिनी चक्रिनी तथा शंखिनी चापिनी शुंडी परिघायुधा सौम्या शेष सौम्येभ्यस्तति सुंदरी परापराणाम परमा त्वमेव परमेश्वरी यच्च किंचित् क्वचिद् वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्ति सा त्वं किं स्तूयसे मया यया त्वया जगत् स्रष्टा जगत् यो जगत् सोपि निद्रावशं नीतः कस्त्वां स्तोतुमिहेश्वरः विष्णु शरीरग्रहण महमीशान एव च स्ते शक्तिमान कह सा शक्तिमा प्रभावै स्वैरदारेर्दे संस्तुता मोहयैतौ दुरादर्शावसुर मधुकटभ प्रबोधम च जगत्स्वामी नीयतामच्युता लघु बोधश्च हन्तुमेतौ महासुरौ ऋषिरुवाच ುತ ತಾಮಸೀ ತತ್ರಸಸ ವಿಷ್ಣು ಪ್ರಬೋಧನಾರ್ಧಾ ನಿಹನ್ತ ಮಧುಕೈಟ ನೇತ್ರ್ಯಸಿ ಬಾಹುಹೃದಭ್ಯಸ್ತೋ ರಸ ನಿರ್ಗಮ್ಯ ದರ್ಶನೆ ತಸ್ಥೌ ಬ್ರಹ್ಮಣೋ ವ್ಯಕ್ತಜನ್ಮನಃ ಉ ಜಗನ್ನಥಸ್ತಯ ಮುಕ್ತೌ ಜನಾರ್ದನ ಏಕಾಣವೆತ ಸದೃಶೇ ಚ ತೌ मदु कयतअबु दुरात्माना वति वीर्य पराक्रमौ क्रोधरक्ते क्षणआवत् तुं ब्रह्मनाम जनितोद्यमौ समुक्ताय ततस्ताभ्याम युये भगवान हरिः पंचवर्ष सहस्राणि बाहुप्रहरणो विबुह ताव प्रति बलोन् मत्तव तो महामायाविमोहितौ उक्तवन्तव वरोस्मतो व्रियतामिति केशवम् श्री भगवानुवाच भवेता मध्ये मे तुष्टव मम वद्यौ भावपि किमनेन वरेनात्र एता वृद्धि वृत्तं मम ऋषिरुवाच वञ्चिताभ्यामिति तदा सर्वमापोमयं जगत् विलोक्य ताभ्याम गदितो भगवान् कमलैकशना आवाम जहि न यत्रोर्वी सलिलेना परिप्लुता ऋषिरुवाच तथेत्युक्त्वा भगवता शङ्खचक्रगदावृता कृत्वा चक्रेण वैच्छिन्ने जघने शियसि तयोः एमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्या देव्यास्तु भूयशृणु वदामि ते ऐम् ओम् जय जय श्रीस्वस्तिश्रीमकंडेयपुराणे सवर्णिन्वतरे दीमहात् मधुकटभवधो नाम पद्मय आहुति ओम एं सांगायै सायुधायै सशक्तिकायै सपरिवारायै सवाहनायै एम बीजाधीष्ठाई महाकालिकायै महाआहुतिम समर्पयामि नमः स्वाहा इति देवी महात्म्ये मधुकैटभवधो नाम प्रद्मोद्यायः सम्पूर्णम्